महिम् नः पन्तानम् मदन परिपंक्ति प्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः तथापि श्रीकाञ्ची विहृति रसिके कोऽपि मनसो विपाकस्त्वत्पाद स्तुतिविधिषु जल्पाकयति माम् गलग्राही पौरन्दर पुरवनी पल्लवरुचां धृतप्रातं यानां हरुण महसामादिम गुरुः समिन्दे बन्दोक स्तबक सहयुद्वादिशि दिशि प्रसर्पन् कामाख्य शरण किरणानां अरुणिमा मरालीनां यानाभ्यसनकलना मूलगुरवे दरिद्राणां त्राण व्यतिकर सुरोध्यानतरवे तमस्कांड प्रौढी प्रकटन तिरस्कार पटवे जनोयं कामाख्याः चरण नलिनाय स्पृहयते वहंती सैंदूरी शरणिमवनं रामरपुरी पुरंद्री सीमन्ते कविकमल बालार्कसुषमा त्रयी सीमन्तिन्याः स्तनतटनि चोलारुणपटी विभान्ति कामाख्य पदनलिनकान्तिर् विजयते प्रणम्री भूतस्य प्रणयकलह त्रस्तमनसः स्मराराते स्थूडावियति गृहमेदीहिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाख्या हृदयमपतन्त्रं विहरताम् ययोः पीटायन्ते विबुधमुकुटीनां पटलिका ययोः सौदायन्ते स्वयमुदयबाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाख्य दिनमनुवरी वर्तु हृदयम् नयन्ती संकोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धकचिता कवीन्द्राणां वृक्कैरव विकसनोद्योगजननी स्फुरन्ती कामाख्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरम् पुरस्तादानं रे पुरविजयिनि स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलह प्ररोहं कामाख्यः चरणयुगली सा विजयति सुपर्वस्त्रीलोलालख परिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणि ज्योतिररुणैः भृतं कान्त्यं बोभिः विश्रुमरमरन्दैः सरसिजैः विदत्ते कामाख्याः चरणयुगलं बन्धुपदवी रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकसुलभम् अलभ्यं मन्दानां ददपि सदा मन्दगतिता विदत्ते कामाख्यः चरणयुगमाश्चर्यलहरि जडाला मञ्जीर स्फुरधरुणरत्नांसु निकरैः
निषीदंती मध्ये न करुचि जरी गांगपयसाम जगत्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां दत्ते तव चरण पातो जयुगली तुला कोटि द्वंद्व क्वणित भणिता भीति वचसोः विनम्रं कामाक्षि विश्रमरमः पाटलितयोः क्षणं विन्यासेन क्षपित तमसोर्मे ललितयोः पुनीयान् मूर्धानं पुरहर पुरंध्री चरणयोः भवानी दृह्येतां भवनि पीडितेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणो ययोल्लाक्षा बिन्दुस्फुरणधरणात् दुर्जटिजटा कुटीराशोणाङ्कम् वहति वपुरेणाङ्ककलिका पवित्री कुर्युर्नः पदतलभुवः पाठलरुचः परागास्ते पाप प्रशमनधुरीणाः परशिवे कणं लब्धुम् येषाम् निजशिरसि कामाक्षिविवशा वलन्तो व्यातन्वन्त्यहमहमिकां वासवमुकाः बलाकामालाभेर्न करुचिमयेभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुली स्फुरन्तः कामाक्षी स्फुटदलितबन्दूकसुहृदः तडिल्लीकायन्ते तव चरणपातो जकिरणाः सरागः सद्वेषः प्रसृमरसरोजे प्रतिदिनम् निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथम् कारम् मातः कथय पद पद्मस्तव सताम् नतानाम् कामाक्षि प्रकटयति कैवल्यशरणिम् जपालक्ष्मीशोणो जनितपरमज्ञाननलिनी विकासव्यासङ्गो विपलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपातो जरमणः नमस्कुर्म प्रेङ्गन् मणिकटकनीलोत्पलमहः पयोदौरिङ्गद्भिः नखकिरणफेनैर्दवलिते स्फुटम् कुर्वाणाय प्रबलचलदौर्वानलसिक वितर्कम् कामाक्ष्य सततमरुणिम्ने चरणयो शिवे पाशायेताम् अलघुनितमः कूपकुहरे दिनादीशायेताम् मम हृदय पातो जविपिने नभो मासायेताम् सरसकवितारीति सरिति त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अदरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणम् नमस्यासं सज्जन् नमुचि परिपन्ति प्रणयिनि निसर्गप्रेङ्कोल कुरलकुलकालाहि सभले न कच्छाया
दुग्धोदधिपयसिते वैध्रुमरुचा प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदन परिपन्ति प्रियतमे क्षणात्ते कामाक्षी त्रिभुवन परीतापहरणे पटीयां संलप्सि पदकमलसेवामृतरसम् ययो सान्ध्यं रोचिः सततमरुणिं निःस्पृहयते ययोश्चान्द्री कान्तिः परिपतति दृष्ट्वा न करुचिं ययोः पाकोद्रेकं पिपटिषति भक्त्या किसलयम् मृदिं नः कामाक्ष्या मनसि चरणौ तौ तनुमहे जघन्नेदं नेदं परमिति परित्यज्य यदिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रशरणौ गवेष्यं कामाक्षी ध्रुवमकृतकानां गिरिसुते गिरामैदं परियं तव चरणपद्मं विजयति कृतस्नानं शास्त्रामृतसरसि कामाक्षिनितरां ददानं वैशद्यं कलितरसम् आनन्दसुदया अलङ्कारं भूमे मुनिजनमनश्चिन्मयमः पयोधीरन्तस्तं तव चरणरत्नं मृगयति मनोगेहे मोहोद्भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षी प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननिते कवीनां चेतोवन् नकररुचि सम्पर्कि विबुध श्रवन्ति श्रोतावत् पटुमुकरितं हंसकरवैः दिनारम्ब श्रीमन् नियतमरुणच्छायसुभगम् मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगम् सदा किं सम्पर्कात् प्रकृतिकठिनैर्ना किमकुटैः तटैर्निहाराद्रेः अधिकमणुना योगि मनसाः विभिन्ते सम्मोहम् शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलम् पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैरम्बोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरित नाना द्विजगणैः चिरादृश्याहंसैः कथमपि सदा हंससुलभम् निरस्यन्ति जाड्यम् नियतजडमद्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनम् पयोजम् कामाक्ष्याः परिहसति पादाब्जयुगले सुराणाम् आनन्द प्रबलनतया मुण्डनतया न केन्दुज्योत्स्नाभिः विसृमरतमः खण्डनतया पयोजश्री
द्वेषं व्रतरततया त्वच्छरणयोः विलासः कामाक्षी प्रकटयति नैषा करदशाम् सितिम् नाकान्तीनाम् नकरजनुषाम् पादनलिनच्छवीनाम् शोणिम् तव जननि कामाक्षि नमने लभन्ते मन्दार घ्रतितनव बन्दूककुसुम स्रजान् समीचीन्यम् सुरपुरपुरन्द्रि कचभराः स्फुरन् मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसाम् वहन्नब्जम् चक्रम् धरमपि च लेखात्मकतया श्रुतो मात्स्यम् रूपम् श्रियमपि दधानो निरुपमाम् त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्री सन्नद्ध स्तबकनिकित स्वैश्च किरणैः विसङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सताम् गम्यशङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयम् तुहि न गिरिराजन्यतनये वषट्कुर्वन्माञ्जीरज कलकलये कर्मलहरि हविंषि प्रोद्दण्डम् ज्वलति परमज्ञानदहनि महीयान् कामाक्षी स्फुटमहसि जोहोति सुधियाम् मनोवेद्याम् मातः तव चरणयज्वागिरिसुते महामन्त्रम् किञ्चिन् मणिकटकनादैर्मृतुजपन् क्षिपन् दिक्षु स्वच्छम् नखरुचिमयम् भास्मनरजः नतानाम् कामाक्षी प्रकृतिपटुरुच्चाट्य ममता पिशाचीम् पादोऽयम् प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दम् तमसि नितराम् जग्मुषिदशाम् दरिद्राम् कामाक्षी प्रकटमनुरागम् विदधति चितेनाच्छाद्याङ्गम् न करुचिपटेनाङ्ग्रियुगलि पुरन्द्री ते मातः स्वयमपि शरद्येव हृदयम् दिनारम्भः सम्पन् नलिन विपिनानामभिनवो विकासो वा सन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षी प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पाद स्मरणमहिमाशैलतनये धृतच्छायम् नित्यम् सरसिरुहमैत्री परिचितम् निधानम् दीप्तीनाम् निखिल जगताम् बोधजनकम् मुमुक्षूणाम् मार्ग प्रतनपटु कामाक्षि पदवीम् पदम् ते पातङ्गीम् परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम्बुधिमत समारोढु मनसः क्रमात् कैवल्याख्याम् सुकृति सुलभाम् सौदवलभीम् लभन्ते निःश्रेणीम् इव जटिति कामाक्षि चरणम् पुरश्चर्याभिस्ते पुरमत न सीमन्ति निजनाः प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिपसरि प्रवाह प्रोद्दण्डीकरण जलदाय प्रणमताम् प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याय स्पृहयति जनोऽयम् जननि ते
मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्राण सुषमा गुणोत्कर्षात्मञ्जीरज कलकलैस्तर्जन पटुः प्रवालं कामाक्ष्याः परिघसति पादाब्जयुगले जगत्रक्षा दक्षा नलिनरुचि शिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वही लीलालोला श्रुतिषु सुरपालादिमुकुटी तटी सीमा दामा तव जयति कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृत जगत्परित्राणौ शोणौ मुनिहृदय लीलैक निपुणौ न कैस्मेरौ सारौ निगमवचसां खण्डित भव ग्रहोन्मादौ पादौ मम मनसि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन्यावकमयम् निरस्यन् कामाक्षी प्रणमनजुषां पङ्कमखिलम् तुलाकोटिद्वन्द्वम् ददपि च गच्छं मतुलतां गिरां मार्गं पातु गिरिवरसुते लङ्कयति ते प्रवालं सौव्रीडं विपिन विवरे वेपयतिया स्फुरल्लीलं बालातपम् अधिकबालं ददतिया रुचिं सान्ध्यां वन्द्यां विरचयतिया वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरञ्जोत्स्नारीतिम् नखमुखरुचाहं समनसाम् वितन्वानप्रीतिम् विकटदरुण अम्बोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिम् शशिशकलचूडः प्रियतमे न काङ्कूर स्मेरद्युतिविदति गङ्गाम्बसि सुखम् कृतस्नानम् ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्चन्नाञ्जीर स्फुरणमणिदीपे मम मनो मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरता भवाम्बोधौ नौखाम् जडिमविपिने पावकशिकाम् प्रणम्रेन्द्रादीनाम् अधिमुकुटमुत्तम् सकलिकाम् जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्चरपुटे शुकस्त्रीम् कामाक्ष्याः मनसि कलये पादयुगलीम् परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमताम् मनोज्ञत्वत्पादो मणिमुकुरमुद्राम् कलयति यदीयाम् कामाक्षी प्रकृतिमसृणाश्चोदकदशाम् विधातुम् चेष्टन्ति वलरिपुवदूटी कचभराः